नमः। ॐ अं कं चं टं तं पं यं सं विं दुं ऐं ह्रीं हं शं धिजाग्रं धिजाग्रं त्रोटय त्रोटय दीप्तं कुरु कुरु स्वाहा। पां पिं पुं पार्वती पूर्णा खां खीं खुं खेचरी तथा शां सिं सुं सरस्वती देव्या मन्त्रसिद्धिं कुरु मे। इदं तु कुञ्जिकास्तोत्रं मन्त्रजागर्ति हेतवे अभक्तेनैव दातव्यं गोपितं रक्ष पार्वती। यस्तु कुञ्जिकया देवी हीनं सरस्वतीं पठेत् नो तस्य जायते सिद्धिररण्ये रोदनं यथा। ॐ दुर्गा दुर्गार्ति समने दुर्गापदे निवारणे दुर्गमचेदने दुर्गसाधने दुर्गनाशने दुर्गतोद्धारणे दुर्नियंत्रे दुर्गमापहा दुर्मज्ञानदा दुर्गदैत लोकदवानला दुर्गमा दुर्गमा लोका दुर्गमात्मस्वरूपिणे दुर्गमार्पदा दुर्गम विद्या दुर्गमाश्रिता दुर्गम ज्ञान संस्थाना दुर्गम ध्यान वासने दुर्गमोहा दुर्मगा दुर्मार्थ स्वरूपणे दुर्गमासुरसानंत्रे दुर्गमायुध धारणे दुर्गमांगी दुर्मता दुर्गम्या दुर्गमेश्वरी दुर्गभीमा दुर्गभामा दुर्गभा दुर्गधारिणी नामावलिमी मांगयस्तु दुर्गाया मानवः। अपराध सहस्राणि क्रियन्ते हर्निशं मया दासोऽयमीति मामत्वा क्षमस परमेश्वरी। आह्वानं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरी। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरी यत् पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरेते यां गतिं समवाप्नोति न तं ब्रह्मादयः सुराः सापराधोऽस्मि शरणं प्राप्तस्त्वं जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद् विस्मृतेर्भ्रान्त्या यन्नूनमधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी कामेश्वरी जगन्माता सहितानन्दविग्रहे ज्ञानार्चामिमां प्रीत्या प्रसीद परमेश्वरी। गुह्याति गुहि गोप्त्री त्वं ज्ञानस्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादात् सुरेश्वरी। खड्गं चक्रगदेषु चाप परिधाञ्छुलं भुशुण्डिं शिरः शङ्खं सन्धतिं करे स्त्रीनयनं सर्वाङ्गभूषावृतां नीलास्मद्योतिमास्य पाददशकां सेवे महाकालिकां। यामस्तौतु स्वपिते हरो कमलजो हन्तुं मधुं कैटभ अक्षस्त्रपरशुं गदेशकुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिञ्जचर्मजलजं घण्टां सुराभाजनं शूलं।